सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चन धनिकः तिष्ठति मरणशय्यायां। तस्य मरणम् आसन्नम् इति वैद्याः अपि जानन्ति। तथापि तैः तस्य प्राणानां रक्षणाय क्रियमाणः प्रयासः न परित्यक्तः। तं धनिकं परितः तिष्ठन्ति पुत्राः, पत्नी, बान्धवाः च। तम् अधिकृत्य एव प्रचलति तेषां सम्भाषणं। धनिकः तु एतत् सर्वं शृणोति शान्ततया। कोऽपि प्रतिस्पन्दः न दृश्यते तस्य मुखे। पुत्रादयः तु तस्य ऐश्वर्यविषये आसक्ताः। अस्य प्राणत्यागस्य अनन्तरं सम्पत्तिविभागः कथं स्यात्, मया कियत् प्राप्येत इत्येव तेषां चिन्ता। गृहस्थं धनं सुवर्णादिकं वा अन्यः यथा न स्वीकुर्यात् तथा जागरूकतां वहन्ति ते। धनिकस्य समीपे तिस्रः देवताः अपि सन्ति: सम्पत्तिः, प्रीतिः, निष्ठा चेति। धनिकस्य श्वासोत्क्रमणं यदा आरब्धं तदा सम्पत्तिः अवदत्, यः मम वर्धने रक्षणे च आसक्तः तम् अहं सेवे। अस्य प्राणनिर्गमनस्य अनन्तरं पुत्रादयः मम विभागं करिष्यन्ति। अहमपि विभक्ता सति तान् आश्रयिष्यामि। यः मम वर्धने रक्षणे च आस्थावान् स्यात् तस्य समीपे स्थिरतया स्थास्यामि। प्रीतिः अवदत्, अस्य धनिकस्य इहलोकव्यापारसमाप्तिसमनन्तरमेव अहम् इतः निर्गमिष्यामि। यः कोऽपि मां तीव्रतया स्मरेत् चेत् तस्य उपसर्पणं करिष्यामि। संविभागे असति तु अनाथता मम। ततः निष्ठा अवदत्, यः मां प्राप्तुं श्रमं नितरां कुर्यात्, यस्य आत्मतत्रं दृढं स्यात्, यस्य श्रद्धा अचला स्यात्, तमेव उपसर्पामि अहम्। मम रक्षणाय सततं यः प्रयतेत तत्र तिष्ठामि। अस्य धनिकस्य इहलोकव्यापारस्य समाप्तेः अनन्तरं ममापि इतः निर्गमनं। मम संविभागः भवितुं न अर्हति। मां प्राप्तुं पुत्रादिषु कोऽपि अविरतं परिश्रमम् अचलां श्रद्धां च यदि वहेत् तर्हि रूपान्तरं प्राप्य तं श्रयेयम्, अन्यथा तु निराश्रया एव अहम्। ऐवाचकाः, अस्मासु यः निष्ठाभावः स्यात् सः प्रयत्नेन परिरक्षणीयः। संविभक्तुम् अनर्हं तत्त्वं तत्। एवं ननु?